सर्वेभ्यः नमो नमः। अद्य अहं डॉक्टर अनिल कुमार शर्मा, प्राध्यापकः, राजकीय वरिष्ठोपाध्याय संस्कृत विद्यालयः विराटनगरं भवतां कृते वाङ्मयादर्शः संस्कृत वाङ्मयादर्शः इति पुस्तकान्तर्गतं वरिष्ठोपाध्याय कक्षायाः कृते नीतिशतकं पाठयामि। नीतिशतकस्य अग्रिमकालांशे भवतां सर्वेषामपि संस्कृत बालकानां हार्दं स्वागतम्। वयं प्रारम्भं कुर्मः। प्रिय छात्राः, संस्कृतभाषायां नीतिशतकस्य निर्माणं भगवता भर्तृहरिणा वर्तमानजीवेभ्यः मानवेभ्यः नीतिशिक्षायाः दानम् इति विचिन्त्य कृतमस्ति। वर्तमाने एतस्मिन् युगे सर्वत्र दोषाः, व्यभिचाराः, अनैतिकता श्रूयते। तस्याः अनैतिकतायाः निराकरणाय भगवता भर्तृहरिणा एतद् एकं खण्डकाव्यं, शतककाव्यम् अस्माकं कृते रचितमस्ति। एतत् काव्यम् अस्माकं सर्वेषां कृते अत्यन्तम् उपयोगी वर्तते। तदेव वयं पठामः। तृष्णां छिन्दि भज क्षमां जहि मदम्, पापे रतिं मा कृथाः। सत्यं ब्रूह्यनुयाहि साधु पदवीं, सेवस्व विद्वज्जनम्। मान्यान् मानय विद्विषोऽप्यनुनय, प्रख्यापय प्रश्रयम्। कीर्तिं पालय दुःखिते कुरु दयामेतत्सतां लक्षणम्। तृष्णां छिन्दि भज क्षमां जहि मदम्, पापे रतिं मा कृथाः। सत्यं ब्रूह्यनुयाहि साधु पदवीं, सेवस्व विद्वज्जनम्। मान्यान् मानय विद्विषोऽप्यनुनय, प्रख्यापय प्रश्रयम्। कीर्तिं पालय दुःखिते कुरु दयामेतत्सतां लक्षणम्। तृष्णां छिन्दि भज क्षमां जहि मदम्, पापे रतिं मा कृथाः। सत्यं ब्रूह्यनुयाहि साधु पदवीं, सेवस्व विद्वज्जनम्। मान्यान् मानय विद्विषोऽप्यनुनय, प्रख्यापय प्रश्रयम्। कीर्तिं पालय दुःखिते कुरु दयामेतत्सतां लक्षणम्। प्रिय छात्राः, अत्र शार्दूल विक्रीडितं नामकं गेयं छन्दः अस्ति। तस्य लक्षणं सूर्याश्वैर्यदिमा सजौ सततगा, शार्दूल विक्रीडितम् एतदस्ति। अस्य प्रसंगः प्रस्तुते श्लोके कविः सज्जनानाम् आचरणं वर्णयन् कथयति। सज्जनानाम् आचरणं वर्णयति। सज्जनाः कीदृशम् आचरन्ति इति अत्र कविः वर्णयति। पदच्छेदः तृष्णां छिन्दि भज क्षमां जहि मदं, पापे रतिं मा कृथा। अत्र तु छिन्नानि एव पदानि सन्ति। द्वितीयचरणे सत्यं ब्रूहि अनुयाहि, अत्र ब्रूहि धन अनुयाहि यणसन्धि अस्ति, कोयणचि द्वारा इकारस्य यकारः भवति।
अनुपसर्ग पूर्वकम या धातु लोट लकार मध्यम पुरुष एकवचने रूपमस्ति अनुयाहि यागति प्रापणे धातु अस्ति अत्र साधूनां पदवी साधु पदवी ताम साधु पदवी षष्ठी समास है सेवस्व लोट मध्यम पुरुष एकवचने आत्मने पदस्य क्रिया अस्ति सेवस्व सेवेथाम सेवध्वम विद्वज्जनम विद्वान चासौ जन है विद्वज्जन है तम विद्वज्जनम अत्र कर्मधारय है मान्यान मानय लोट मध्यम पुरुष एकवचनम मानयेति विद्विषः अपि विद्विट विद्विड विद्विषौ विद्विषः विद्विषम विद्विषौ विद्विषः द्वितीय बहुवचनम् अस्ति अत्र विद्विषः अपि उत्तरपूर्वकम् अपि अनुनय अप्यनुनय इको यणचि अस्ति अत्र अनुपसर्ग पूर्वक निधातु नय लोट मध्यम पुरुष एकवचने रूपम प्रख्यापय अत्रापि लोट मध्यम पुरुष एकवचने रूपम प्रश्रयम् कीर्तिं पालय दुःखिते कुरुदयाम् एतत् सतां लक्षणम् इति अत्र पदच्छेदः अस्ति अन्वयं पश्यामः अत्र कविः मनुष्यान् संकेत्य वदति हे मनुष्य हे मानव तृष्णां छिन्धि क्षमां भज क्रियापदं वाक्यान्ते आगच्छति अन्वयकरणे मदं जहि पापे रतिं मा कृथाः सत्यं ब्रूहि साधु पदवीम् अनुयाहि विद्वज्जनं सेवस्व मान्यान् मानय विद्विष अपि अनुनय प्रस्त्रयं प्रख्यापय कीर्तिं पालय दुःखिते दयां कुरु एतत् सतां लक्षणम् व्याख्यानं कुर्मः हे मनुष्य हे मानव तृष्णाम इत्युक्ते अलभ्य पद धनाभिलाष पिपासा लोभ है सरल भाषायां तृष्णाम इत्युक्ते लिप्साम लोभम अन्यस्य धनाभिलाषम अन्यस्य धनस्य अन्यस्य धनं प्राप्तुम अभिलाषाम छिन्धि विदारय नाशय तृष्णां छिन्धि तृष्णां नाशय क्षमां भज सहनशीलतां भज इत्युक्ते सेवस्व सहनशीलतां पालय मदम अर्थात अहंकारम दर्पम जहि अर्थात त्यज मुंच विनाशय पापे किल्बिषे दुष्कृत्ये दुष्कर्मणि अकर्मणि रतिम मा रतिना प्रीति रतिम इत्युक्ते प्रीतिम मा कृथा न कुरु अर्थात पाप कर्मणि रतिम प्रीतिम मा कुरु सत्यं ब्रूहि ऋतम अमृतम ब्रूहि कथय उच्चारय सर्वदा सत्यवचनम पद साधु पदवीं सज्जनानां मार्गम साधु मार्गम पदवीनां मार्ग द्वितीयान्तं पदमस्ति तो सज्जन मार्गम साधूनां पंथानम अनुयाहि अनुसर अनुगमनम कुरु अनुगच्छ विद्वज्जनम पंडित समूहम पंडित जनम सेवस्व सेवां कुरु मान्यान् मान्य जनान् पूजनीयान् पूज्यान् मानय पूजय अर्चय विद्विषः अपि विद्विष अर्थात शत्रु द्वितीय बहुवचनमस्ति तो शत्रून् अपि अरीन् अपि अनुनय प्रसादय प्रश्रयम् अर्थात विनम्रतां विनयं प्रख्यापय प्रकटय कीर्तिम अर्थात यशः द्वितीयान्तं पदमस्ति यशः यशसि यशांसि प्रथमा यशः यशसि यशांसि द्वितीया
ये असुन प्रत्यांत शब्द अस्ति यशस् तेजस् पयस् वयस् मनस् वर्चस् सर्वे असुनन्त शब्दाः नपुंसी भवन्ति पयः पयसि पयांसि वयः वयसि वयांसि एवमेव यशः यशसि यशांसि। अत्र द्वितीया एकवचनमस्ति। तो कीर्तिम अर्थात यशः पालय रक्ष दुःखिते दुःखयुक्ते जने कष्टापन्ने मनुष्ये कष्टपीडिते जने दयां कृपां कुरु विधेहि कृपां विधेहि एतत् इदं सतां साधूनां सज्जनानां लक्षणम् आचरणं वर्तते। प्रिय छात्राः, एतस्य भावार्थः अस्ति हे मानव धन पिपासां विना विदारय विनाशय क्षमां सेवस्व अहंकारं त्यज पापाचरणे अनुरागः न करणीयः सत्यवचनं वदनीयं सज्जनानाम् आचरणम् आचरणीयं विद्वज्जनैः सह संपर्कः करणीयः पूज्य जनाः पूजनीयाः शत्रूनपि प्रसादय विनम्रतां प्रकटय कीर्तिः रक्षणीया पालनीया दुःखिते जने दयां कुरु यतो हि एतत् सर्वं सत्पुरुषाणाम् आचरणं विद्यते। अंतिमया पंक्त्या समर्थनमस्ति कि एतत् सर्वम् आचरणं कर्तव्यं यतो हि एतत् सर्वमपि सत्पुरुषाणाम् आचरणं वर्तते। अत्र व्याकरणं सामान्यतया चर्चा कृता अस्ति। पुनरपि तृष्णा न टाप् तृष्णा शब्दः अस्ति टाबन्तं पदमस्ति तत्र द्वितीया एकवचनं तृष्णां छिन्दी छिन्न धातु लोट मध्यम पुरुष एकवचने रूपम जहि हन धातु लोट मध्यम पुरुष एकवचने। तो हे मनुष्य त्वम इति कर्तृपदम अस्ति। हे मनुष्य त्वम त्वम इति कर्तृपदम विचार्य सर्वत्र लोट मध्यम पुरुष एकवचने क्रिया अस्ति। मानय मान णिच लोट मध्यम पुरुष एकवचने रूपम विद्विषय विउपसर्ग पूर्वक द्विष धातु क्विपकरणेन विद्विट विद्विड इति प्रथमाया एकवचने द्वितीय बहुवचने भवति विद्विषः। प्रश्रयं प्रउपसर्ग श्री धातु अच प्रत्यय द्वितीय एकवचने प्रश्रयं। प्रख्यापय प्रउपसर्ग चक्षिं धातु ख्या आदेश भूत्वा प्रख्याणिच लोट मध्यम पुरुष एकवचने रूपम्। दुःख इतच करणेन दुःखिता तस्मिन् दुःखिते। कोशः तृष्णे स्पृहा पिपासे द्वे तृष्णा स्पृहा पिपासा पर्यायाः सन्ति। दर्पोवलेपोवष्टम्भश्चित्तोद्रेकस्मयमदः दर्पः अवलेपः अवष्टम्भः चित्तोद्रेकः चित्त उद्रेक चित्तस्य उद्रेकः स्मयः मदः एते पर्यायाः सन्ति। द्विड विपक्षा हितामित्र दस्यु क्षात्रव शत्रवः द्विट विपक्ष अहित अमित्र दस्यु क्षात्रव शत्रवः ये पर्यायाः सन्ति परस्परम्। प्रिय छात्राः, एतस्य श्लोकस्य भवतां पाठ्यक्रमे योजनस्य उद्देश्यमस्ति अस्माभिः सर्वैः अपि सत्पुरुषाणाम् आचरणम् आचरणीयम्। सर्वत्र असाधु आचरणं दृश्यते, व्यभिचाराः दृश्यन्ते, धन पिपासा कारणात् अनेके दोषाः भवन्ति समाजे, क्षमाया अभावात् सर्वेषां सम्बन्धानां नाशः भवति, अहंकार कारणात् सर्वं नष्टं भवति, पापाचरणात् यत् अनुचितं तत् सर्वं भवति, असत्यवचनात् अनिष्टमपि भवितुम् इत्युक्ते एतानि सर्वाणि यानि आचरणानि सन्ति तैः आचरणैः सर्वं हानिकरं सर्वं कष्टकरं भवति, अस्माकं जीवनं नष्टं भवितुम् अर्हति। अतः प्रिय छात्राः, भवन्तः समाजं गत्वा अत्र पठित्वा पुनः समाजं यदा गमिष्यन्ति गृहस्थधर्माचरणं करिष्यन्ति तदा एतानि सर्वाणि लक्षणानि भवद्भिः आचरणीयानि, नो चेत् भवतां जीवनम् अपि कष्टकरं भविष्यति। अतः तन्न स्यात् तदर्थमेव संस्कृत शिक्षा विभागे भवतां पाठ्यक्रमे नीतिशतकमिति पुस्तकं
निर्धारितमस्ति। अस्तु, अग्रिमं श्लोकं पठामः। बहु मधुरं छन्दः अस्ति अत्रापि। मनसि वचसि काये पुण्यपीयूषपूर्णा त्रिभुवनमुपकार श्रेणिभिः प्रीणयन्तः परगुण परमाणु पर्वतीकृत्य नित्यम् निज हृदय विकसन्तः सन्ति सन्तः कियन्तः मनसि वचसि काये पुण्यपीयूषपूर्णास्त्रिभुवनमुपकार श्रेणिभिः प्रीणयन्तः परगुण परमाणु पर्वतीकृत्य नित्यम् निज हृदि विकसन्तः सन्ति सन्तः कियन्तः मनसि वचसि काये पुण्यपीयूषपूर्णास्त्रिभुवनमुपकार श्रेणिभिः प्रीणयन्तः परगुण परमाणून् पर्वतीकृत्य नित्यम् निज हृदि विकसन्तः सन्ति सन्तः कियन्तः। अत्र मालिनी नामकं मधुरं गेयं छन्दः अस्ति। तस्य लक्षणमस्ति न नमययुतेयम् मालिनी भोगिलोकैः न नमययुतेयम् मालिनी भोगिलोकैः न नमययुतेयम् मालिनी भोगिलोकैः न नमययुतेयम् मालिनी भोगिलोकैः। प्रसंगः अस्ति अस्य प्रस्तुते श्लोके कविना वर्णितं यत् एतादृशाः गुणयुक्ताः महापुरुषाः सदैव विरलाः दृश्यन्ते। महापुरुषाः समाजे विरलाः एव भवन्ति इति यत्र कविः वर्णयति। पदच्छेदं कुर्मः। मनसि वचसि काये पुण्यपीयूषपूर्णा। पुण्यपीयूषं पुण्यं चेतत् पीयूषं या पुण्यम एव पीयूषं। पुण्यपीयूषं कर्मधारयः पुण्यपीयूषेण पूर्णाः। पुण्यपीयूषपूर्णा कर्मधारय गर्भित तृतीय तत्पुरुषः अस्ति। अत्र त्रयाणां भुवनानां समाहारः त्रिभुवनम्। उपकारस्य श्रेणयः उपकार श्रेणयः ताभिः उपकार श्रेणिभिः। षष्ठी समासः क्षत्रि प्रत्यांतं पदमस्ति। प्रीणयन् प्रीणयन्तौ प्रीणयन्तः क्षत्रि प्रत्यांतं प्रथमाया बहुवचनं पदमस्ति। परेषां गुणाः परगुणाः परगुण परमाणून् परमाश्च ते अणवः परमाणवः परगुणानां परमाणवः तान् परगुण परमाणून्। अत्र परेषां गुणा परगुणा षष्ठी समास है और परमाणवः परमाश्च ते अणवः कर्मधारय और परगुणानां परमाणवः अत्र षष्ठी समासः अस्ति। पर्वतीकृत्य अपर्वतान् पर्वतान् कृत्वा गति समासे अस्ति। अत्र अशुक्लं शुक्लं कृत्वा शुक्लीकृत्य। तथैव अत्रापि गति समासः नित्यं निअव्ययात्य प्रत्ययकरणेन अव्ययं भवति। नित्यं निज रिधि निजस्य रिधि निज रिधि निज रिधि विकसन्तः विकसन विकसन्तौ विकसन्तः सन्ति सन्तः कियन्तः। अंतिम पंक्तौ
सन्तः सन्ति सन्तः कियन्तः अत्र अनुप्रासः अस्ति। अनुप्रास अलङ्कारः अत्र सुस्पष्टं दृश्यते। पुनः अर्थयोजने ज्ञानं भविष्यति यत् कियन्तः इति पदस्य प्रयोगः अस्ति। सन्तः कियन्तः सन्ति अर्थात् विरलाः इति अर्थे अत्र आपतितं भवति। तो अर्थापत्ति अलङ्कारः अपि अस्ति अत्र अन्तिम पंक्तौ एव। निजरिधि विकसन्तः सन्तः कियन्तः सन्ति अर्थात् न्यूनाः विरलाः एव सन्ति। एतस्य अन्वयं कुर्मः। मनसि वचसि काये पुण्यपीयूषपूर्णाः यथावत् अस्ति। अत्र सत्त्वसन्धिः अस्ति। पूर्णाः विसर्गस्य से भवति। त्रिभुवन उपकारश्रेणिभिः प्रीणयन्तः यथावत् नित्यं परगुण परमाणून् पर्वतीकृत्य निजरिधि विकसन्तः सन्तः कियन्तः सन्ति। अंतिम चरणे किंचित् परिवर्तनं। प्रायशः सरलमेव अस्ति अन्वयः। व्याख्यानं कुर्मः। मनसि वचसि काये। मनसि नाम अंतःकरणे चेतसि। वचसि इत्युक्ते वाण्यां वचने। काये इत्युक्ते शरीरे देहे। पुण्यपीयूषपूर्णा। पुण्य नाम सुकृत रूपी यत् अमृतम अस्ति। सुकृत रूपी यत् पीयूषम अमृतम अस्ति। पुण्य रूपी यत् अमृतम अस्ति तेन पुण्यामृतेन पूर्णाः भरिताः पूरिताः। पुण्यामृत द्वारा परिपूर्णाः उपकार श्रेणिभिः उपकार समूहैः परंपराभिः हिताचरणस्य समूहैः त्रिभुवनं जगत्त्रयं प्रीणयन्तः तोषयन्तः प्रसीदन्तः नित्यं सर्वदा सदैव परगुण परमाणु अन्येषां गुणानां ये परमाणवः सन्ति तान् अर्थात् अन्येषाम् अति अल्प गुणान् अपि पर्वतीकृत्य शैलान् इव महत्तरान् कृत्वा विशालान् कृत्वा अन्येषां लघु अल्प गुणान् अपि विशालान् वर्णयित्वा निजरिधि विकसन्तः स्वस्य अंतःकरणे विकसन्तः प्रसीदन्तः विलसन्तः सन्तः साधवः सज्जना महापुरुषाः कियन्तः कियान् कियन्तौ कियन्तः कति संख्याकाः अर्थात् कतिपये विरलाः सन्ति। ऐसे अर्थे अत्र आपत्ति द्वारा आगच्छति। अर्थापत्ति अलङ्कारः अस्ति अत्र। सन्ति विद्यन्ते अर्थात् न्यूनाः एव सन्ति विरलाः एव सन्ति इति अत्र अस्ति। प्रिय छात्राः अत्र सन्तः इति पदमस्ति। तस्य पदस्य विशेषणानि सन्ति। मनसि वचसि काये पुण्यपीयूषपूर्णाः एतत् पदं समस्तमपि। पुनः द्वितीयं विशेषणमस्ति त्रिभुवनं प्रीणयन्तः केन उपकारस्य श्रेणिभिः। तृतीयं विशेषणं नित्यं परगुण परमाणुं पर्वतीकृत्य निजरिधि विकसन्तः। ये त्रीणि अपि वाक्यानि तत्र सन्तः इति पदस्य विशेषणरूपेण सन्ति। विशेषणानि सन्ति। अस्य भावार्थः हृदये वाण्यां शरीरे च मनवचन कर्मणि च शरीरे च सत्कर्माचरण तत्पराः पवित्रामृतेन परिपूरिताः भरिताः भुवनत्रयम् उपकारेण संतोषयन्तः परेषाम् अत्यल्प गुणान् पर्वतान् इव बृहत्तरान् विशालान् कृत्वा निजरिधि स्वकीये अंतःकरणे आनन्दम् अनुभवन्तः एतादृशाः सत्पुरुषाः संसारे अत्यल्प संख्यकाः विरलाः एव सन्ति। अर्थात् यथा साधूनाम् एतानि लक्षणानि सन्ति तानि अस्माकं ये नीतिशतकं पठामः तेषामपि भवेत् इति कामनया एव अत्र एषः श्लोकः अस्ति। व्याकरणं पूर्णा इत्यत्र प्री धातु अस्ति। क्तः प्रत्यय बहुवचने रूपमस्ति। पूर्णः पूर्णौ पूर्णाः। त्रिभुवनं द्विगु समास अस्ति। संख्या पूर्वो द्विगुः। त्रयाणां भुवनानां समाहारः। समाहार द्विगु अस्ति। प्रीणयन्तः प्रीणिच क्षत्रि बहुवचने रूपमस्ति। प्रणयन् प्रणयन्तो प्रणयन्तः अतः ते इति अस्ति। तौ ते
पर्वतीकृत्य पर्वतच्वे इत्वं कृत्वा दीर्घम क्रिय और ल्यप पर्वतीकृत्य विकसंत विकस क्षत्रि बहुवचने विकसंत है संत अस धातु क्षत्रि प्रत्यय सत सन संतौ संत है कोश स्वांत ऋण मानसम मन है स्वांत है स्व अंत है ऋत मानसम मन है पर्याय सन्ति पीयूषम अमृतम सुधा पीयूषम अमृतम सुधा इति अमर है मालिनी छंद है अर्थापत्ति पुनरुप्रास है इति अलंकार द्वयमस्ति अस्तु अग्रिमं श्लोकं गायामः किं तेन हेमगिरिणा रजताद्रिणा वा यत्राश्रिताश्च तरवस्तरवस्तैव मन्यामहे मलयमिव यदाश्रयेण कंकोलनिम्बकुटजा अपि चन्दनास्यु किं तेन हेमगिरिणा रजताद्रिणा वा यत्राश्रिताश्च तरवस्तरवस्तैव मन्यामहे मलयमिव यदाश्रयेण कंकोलनिम्बकुटजा अपि चन्दनास्युः वसंत तिलका नामकं छंद है अत्र छात्राः बहु मधुरम गेयम छंद अस्ति उक्ता वसंत तिलका तभ जा जगौग उक्ता वसंत तिलका तभ जा जगौग उक्ता वसंत तिलका तब जा जगौग उक्ता वसंत तिलका तब जा जगौग अत्र प्रसंगे अस्ति प्रस्तुते श्लोके कविः भर्तृहरिः वर्णयति यत् गुणरहितान् निर्गुणान् स्वाश्रितान् कृत्वा निर्गुणजनान् आश्रयं दत्त्वा आश्रितान् कृत्वा विधाय महान्तः जनाः महापुरुषाः आश्रयदातारः महापुरुषाः सगुणान् कुर्वन्ति गुणयुक्तान् कुर्वन्ति अर्थात निर्गुण जनान् अपि कृपां कृत्वा स्वाश्रये गृहीत्वा तान् अपि सगुणान् कुर्वन्ति इति अत्र बहु सम्यक्तया वर्णितमस्ति अस्य पदच्छेदं कुर्मः किं तेन हेमगिरिणा हेमस्य अथवा हेमनः गिरि हेमगिरि तेन हेमगिरिणा षष्ठी समासे अस्ति रजतस्य अद्रि रजताद्रि अत्रापि षष्ठी तेन रजताद्रिणा वा यत्र आश्रिताश्च दीर्घे अस्ति आश्रिताः च सत्वश्च्युतं तरवः ते तरवस्ते तरवस्तरवः तरवः तरवः ते एव तरवः तरवः अत्र सत्वसन्धि अस्ति तरु तरु तरवः अत्रापि तरवः ते अत्र ते अस्ति सेतौ ते लोपशाकल्यस्य द्वारा एकारस्य अयादेशे अस्ति यकारस्य लोपे भवति विकल्पेन अतः ते एव दृश्यते ते एव अस्ति इति वस्तुतः अत्र लोपे अस्ति कारस्य मन्यामहे लोट मध्यम पुरुष लट लकारस्य मध्यम पुरुष उत्तम पुरुषस्य बहुवचनमस्ति मन्यामहे मन्ये मन्यावहे मन्यामहे मलयम् एव यदाश्रयेण यस्य आश्रयेण षष्ठी समासे अस्ति यत्र कंकोल निम्ब कुटजा कंकोलश्च निम्बश्च कुटजश्च कंकोल निम्ब कुटजाः इतरेतर द्वन्द्वे अस्ति यत्र अपि चन्दनाः स्युः इति यत्र सामान्य पदच्छेदः अस्ति अन्वयं कुर्मः तेन हेमगिरिणा किं तेन हेमगिरिणा इत्यत्र तेन हेमगिरिणा रजताद्रिणा वा किम् यत्राश्रिताः तरवः यत्र च आश्रिताः तरवः ते तरवः एव अर्थयोजनाय मध्ये वयं तु मलयम् एव मन्यामहे
यदाश्रयेण कंकोल निम्ब कुटजाः अपि चंदनाः स्युः। सरल एव अस्ति अन्वयः। व्याख्यानं कुर्मः। तेन अमुना प्रसिद्धेन वर्ण्यमानेन हेमगिरिणा हेम पर्वतेन स्वर्ण पर्वतेन अर्थात सुमेरु पर्वतेन स्वर्ण पर्वत स्वर्णगिरिणा च रजताद्रिणा वा रौप्य रजतम रूप्यम हिमालय रजताद्रि अस्ति हिमालय श्वेत वर्णीय रजतस्य यथा वर्ण श्वेत तथैव हिमालय अस्ति रौप्य रजतम रूप्यम तो रूप्यस्य पर्वतम अर्थात रौप्य पर्वत हिमालय हिमालयेन कैलासेन वा अर्थात सुमेरु पर्वतेन हिमालय पर्वतेन वा किम किम प्रयोजनम यत्र यस्मिन् प्रदेशे हेमाद्रि मध्ये अथवा रजताद्रि मध्ये आश्रिताः तरवः विराजमानाः संस्थिताः स्थिताः वृक्षाः ते तरवः एव वृक्षः एव भवन्ति। स्वर्ण पर्वतेन सुमेरु पर्वतेन अथवा हिमालय पर्वतेन किं प्रयोजनम यत्र द्वयोऽपि पर्वतयोः आश्रिताः वृक्षाः वृक्षाः एव भवन्ति। वयं सर्वे तु मलयम एव मन्यामहे मलयाचलम एव मन्यामहे बहुमान सदृशम पश्यामः स्वीकुर्मः मलयाचलम एव स्वीकुर्मः। किमर्थम यदाश्रयेण अत्र काव्यस्य लिंगम अस्ति अतः काव्यलिंग अलंकार अस्ति कार्यस्य हेतु वर्णितमस्ति। किमर्थम मन्यामहे करे यदाश्रयेण यस्य आश्रयेण आश्रयदानेन कंकोल निम्ब कुटजाः एते कंकोलः कटवः कटु वृक्षाः सन्ति। कंकोल वृक्ष है निम्ब वृक्ष है अरिष्टम अस्ति निम्ब बहु प्रसिद्धम। कुटज वृक्ष है कुटज नाम गिरिमल्लिका इति अस्ति तस्य नाम। एते कटु वृक्षाः अपि चंदनाः स्युः। एते चंदन गंध संयुक्ताः भवन्ति। अर्थात सुमेरु पर्वत द्वारा भी बहु प्रयोजनम नास्ति कैलास अथवा हिमालय पर्वत द्वारा पर्वतेनापि बहु प्रयोजनम नास्ति यतो हि अनयो द्वयोः अपि पर्वतयोः विराजमानाः वृक्षाः वृक्षा एव भवन्ति तत्र किमपि परिवर्तनं न भवति। वयं तु मलयाचलस्य एव सम्मानं कुर्मः यस्य मलयाचलस्य आश्रयेण कंकोल निम्ब कुटज सदृशाः कटुवृक्षाः अपि चंदनाः चंदन गंधान्विताः स्युः भवन्ति भवेयुः। निर्गुणाः अपि सगुणाः भवेयुः। अर्थात सज्जनानां संगति द्वारा दुर्जनाः अपि गुणशीलाः भवन्ति इति अत्र व्याख्या अस्ति। अस्य भावार्थः सुवर्ण पर्वतेन सुमेरु पर्वतेन रौप्यगिरिणा यथा हिमालयेन वा किं प्रयोजनम् नास्ति किमपि प्रयोजनम्। यत्र स्थिता वृक्षाः पूर्वरूपाः सामान्य पादपाः एव सन्ति न तु सुवर्ण रजत रूपाः। वृक्षाः वृक्षरूपेण एव भवन्ति न स्वर्णाः भवन्ति न रजताः भवन्ति। वयं तु मलयाचलमेव बहु प्रशंसामः यतो हि यस्य मलय पर्वतस्य आश्रिताः कंकोल निम्ब गिरि मल्लिका नाम युक्ताः वृक्षाः अपि चंदन गंध संयुक्ताः भवन्ति। प्रिय छात्राः ये साधु स्वभाव अस्ति चंदनम नाम चंदन संगति अर्थात साधु संगति अस्ति। एते निर्गुणाः असन्ति निर्गुणाः अपि साधु संगति कारणात् सुगंधयुक्ताः भवन्ति। अर्थात चंदन संगत्या निम्बादय वृक्षाः अपि चंदन सुगंधिनः भवन्ति। तथैव सज्जन संगत्या दुर्जनोऽपि गुणवान् सज्जनः जायते। अतः गुणवान् सर्वत्र पूज्यते उक्तं च विद्वान् सर्वत्र पूज्यते। व्याकरणं सामान्यतः पठितं। यदाश्रयेण यस्य आश्रये यदाश्रयः तेन यदाश्रयेण षष्ठी समासः पूर्वं
मया उक्तः एव। कंकोल निम्ब कुटजाः कंकोलाश्च निम्बाश्च कुटजाश्च इतरेतर द्वन्द्वः। कोशः मेरु सुमेरु हेमगिरि पर्यायाः सन्ति। पिचु मंदश्च निम्बः एते पर्यायाः सन्ति। पिचु वृक्षः मंद वृक्षः निम्ब वृक्षः। कुटजः शक्रो वत्सको गिरिमल्लिका एते पर्यायाः सन्ति। वसंतिलका नामकं छन्दः। और चन्दनास्यु इत्यत्र काव्यस्य लिंगं दृश्यते, अतः काव्यलिंग अलङ्कारः अस्ति। प्रिय छात्राः, अहं चिन्तयामि यत् एभिः त्रिभिः श्लोकैः भवन्तः उपकृताः सञ्जाताः। वयं पुनः अग्रिमान् श्लोकान् स्वीकृत्य मिलामः। तावत् भवद्भ्यः सर्वेभ्यः नमो नमः। पुनः मिलामः।